ॐ तच्चक्षुर्देवहितं पुरस्ताच्छुक्रमुच्चरत पश्येम शरदः शतं जीवेम शरदः शतगुं शृणुयाम शरदः शतं प्रब्रवाम शरदः शतमदीनाः स्याम शरदः शतं भूयश्च शरदः शतात्त। कात्यायन विरचिता सर्वानुक्रमणी सर्वानुक्रमण्यामयं पाठः ऋग्वेदस्य सर्वानुक्रमणी वर्तते। कात्यायनेन विरचिता सर्वानुक्रमणी ऋग्वेदाम्नाये साकल के सूक्त प्रतीक ऋक् संख्य ऋषि दैवत छंदांश अनुक्रामिष्यामो यथोपदेशम। साकल संहिता साकल नामनी या शाखा वर्तते। विशिष्य तस्यां शाखायां सूक्तस्य स्थिति किं वर्तते, कियन्ति सूक्तानि सन्ति, सूक्तानां विभाजनक्रमः कः वर्तते, सूक्तस्य विभाजने कः नियमः अंगीकृतः, कथं तावत् सूक्तस्य निर्धारणं कृतं, किं वैशिष्ट्यं, तथा ऋक् संख्या कियन्तः मंत्राः विद्यन्ते, मंत्राणां संख्या, ऋक् संख्या, ऋषिः कश्चासो ऋषिः, कस्य मंत्रस्य कस्याः ऋचः, कः ऋषिः, ऋषि इत्युक्ते यः मंत्रं ददर्श, यः मंत्रं दृष्टवान् असौ ऋषिः भवति। दैवतं तदनु दैवतं कः अस्य मंत्रस्य देवः अस्ति, किं दैवतं, छंदांसि छंदः छंदसि छंदांसि, किं छंदांसि, कस्मिन् छंदसि इयं ऋक् पठिता वर्तते, अस्य मंत्रस्य किं छंदः, छंदः छंदसि छंदांसि, अनुक्रमिष्यामः यथोपदेशम्, अनुक्रमिष्यामः यथोपदेशम्, उपदेशम् अनतिक्रम्य यथोपदेशम्, अनुक्रमिष्यामः। अत्र भवति संदेहः, प्रश्नः, शंका उदेति, यत् कथम् अनुक्रमिष्यामः, अनुक्रमिष्यामि कथं नहीं, एकः एव वाचकः, एकः एव ऋषिः प्रवर्तकः, असौ खलु कथं बहुवचनत्वेन अत्र प्रयोगं करोति, प्रयोगे किं वैशिष्ट्यं, यथोपदेशम् अनुक्रमिष्यामः। अत्र अस्मिन् प्रसंगे सद्गुरुशिष्यस्य भाष्यं वर्तते। वेदार्थदीपिका भाष्यं प्रवर्तते। तस्यां टीकायां एको हि शौनकाचार्य शिष्यः भगवान् कात्यायनः, शौनकाचार्य शिष्यः भगवान् कात्यायनः कथं बहुवचनं, बहुवचने को भी प्रायः एकः ही शिष्यः उच्यते। व्याख्येयार्थबहुत्वेन बहुमानेन चात्मनः व्याख्यात्रात्मन्यथारोप्य बहुत्वं तो प्रयुज्यते। यथा हि निधिमासाद्य प्रयुञ्जानस्तु दृश्यते, एते वयं समृद्धार्था
देवस्मासु देवोस्मासु प्रसीदति। व्याख्येयार्थबहुत्वेन अर्थबहुत्वेन प्रयोजनबहुत्वेन बहुमानेन चात्मनः अर्थबहुत्वं प्रयोजनं बहुत्वं दृष्ट्वा आत्मनः बहुमानेन एक आत्मवादः बहव आत्मवादः तब बहुमानेन चात्मनः तत् अहं सर्वेषु जीवेषु अस्मि अहमेव तथा समष्टि व्यष्टि भेदेन वेदान्ते काचित् प्रक्रिया अंगीकृता। व्यष्टि भेदेन समष्टि भेदेन व्यष्टि एकस्य भवति समष्टि समग्रस्य प्रवर्तते व्यष्टौ व्यक्तिः भवति समष्टौ सम्पूर्णं जगत् एकस्मिन् प्रवर्तते। बहुमानेन चात्मनः व्याख्यात्र आत्मनि अथारोप्य आत्मनि अथा सर्वम् आरोप्य बहुत्वं तु प्रयुज्यते। सर्वजनप्रतिनिधि भूतोऽहं यथा भवति तद्वदेव आत्मानं बहुमन्यते बहुत्वं तथा च एकस्यैव आत्मा बहुधा स्तूयते ऋग्वेदे दैवतकाण्डे। यथा हि निधिमासाद्य प्रयुञ्जानस्तु दृश्यते एते वयं समृद्धार्था देवोस्मासु प्रसीदति। एते वयं समृद्धार्था ऋग्वेदस्य ये ऋषयः यानि दैवतानि यानि छन्दांसि तानि एते सर्वे समृद्धार्थाः। एतेषां सर्वेषां ज्ञानेन अर्थस्य प्रयोजनस्य समृद्धिर्भवति प्रयोजनं सिद्ध्यति तथा च देवः समासु प्रसीदति देवः प्रसन्नो भवति। यतोहि एकैकस्य मन्त्रस्य कदाचित् एकः देवः एका देवता वा बहुत्र एकस्यैव मन्त्रस्य बह्व्यः देवताः प्रोक्ताः। यदि चेत् यस्य देवस्य यः मन्त्रः वर्तते मन्त्रेण आकृष्टाः देवताः कर्मफलम् अवश्यमेव प्रयच्छन्ति याजकेभ्यः प्रार्थकेभ्यः। तस्मात् देवः समासु प्रसीदति प्रसन्नो भवति प्रसीदति देवः। अतः अग्निहोत्रादि विश्व कथयति यतो न हि एतज्ज्ञानं ऋते श्रौतस्मार्थ कर्म प्रसिद्धिः। एतज्ज्ञानं ऋते एतज्ज्ञानं ऋते बिना यदि चेत् मंत्रपाठः विधीयते गणानां त्वा गणपतिगुं हवामहे रचं वाचं प्रपद्ये अग्निमीले पुरोहितं यज्ञस्य देवमृत्युजं होतारं रत्नधातमं। मंत्रः ज्ञायते परन्तु अस्य मंत्रस्य कः ऋषिः मधुच्छन्दा ऋषिः अग्निर्देवता गायत्री छन्दः। यदि ऋषि छंद देवतानां ज्ञानं न भवति तर्हि तस्य मंत्रस्य फलं कुण्ठितं भवति न प्राप्यते। तस्मात् अत्र कात्यायनो ब्रवीति न हि एतद् ज्ञानं ऋते ऋते ज्ञानं श्रौतस्मात् कर्म प्रसिद्धिः। न तो श्रौतकर्मणः प्रसिद्धिर्भवति न स्मार्तकर्मणः प्रसिद्धिर्भवति। मंत्राणां ब्राह्मणार्षे छंदो दैवत विद्या
जनाध्यापनाभ्याम श्रेयो अधिगच्छति। ब्राह्मण मंत्राणां ब्राह्मणार्थे छंदो दैवत विद्या। ये मंत्राः पठिताः तेषां मंत्राणां ब्राह्मणम् अर्थविज्ञानम् ऐतरेय ब्राह्मणं शतपथ ब्राह्मणं ब्राह्मणेषु मंत्रेषु यद्विज्ञानं तो दृष्टं वर्तते अदृष्टं वर्तते निगूढ़ं वर्तते। आर्षेय ऋषि छंदो दैवत विद्या जनाध्यापनाभ्यां श्रेयः अधिगच्छति। श्रेयः श्रेयसः लाभः भवति, श्रेयः प्राप्यते, श्रेयश्च प्रेयश्च द्वौ मार्गौ कठोपनिषदि वर्तेते। तस्माद् श्रेयः अधिगच्छति श्रेयः प्राप्नोति मानवः। एताभ्याम् एवान्येवं विदो यातयामानि छन्दांसि भवन्ति। इत्यनेन अस्मात् ज्ञानादृते सौतस्मार्थकर्मणोः फलप्रदान संभवाय वादोऽपि नास्ति। ऋष्याद्य अज्ञानेन कदाचित् किं ब्रूते किं जना किं कथयति। यदि ऋषि छंद देवतानां ज्ञानं नास्ति तथापि मंत्रस्य पाठः विधेयः। किंचित् पुष्प फलेति वा न फलेति न प्राप्यते। तस्मात् ऋषीणां छन्दसां देवतानां ज्ञानं नूनमेव कर्तव्यम्। मंत्रकंटकत्वात् जागकंटकत्वात् अनधिकृतत्वात् च। यदि न वेत्ति न जानाति तर्हि किं भवति। तस्य कृते अविदित्वा ऋषिं छन्दो देवतं योगमेव च योऽध्यापयेत् जजेद्वापि पापीयान् जायते तु सः। अद्य महानगरे विशिष्य बहवः पंडिताः आडम्बरधराः बहुविधः भाले अंकृताः चन्दनाः दृश्यन्ते। पंडिताः मंत्रज्ञानशून्याः प्रयोगशून्याः तथापि आडम्बरबलात् धनार्जनं कुर्वन्ति। तो अविदित्वा ऋषिं छन्दः, यः ऋषिं न जानाति छन्दो न जानाति तथापि जजति याजयति दैवतं न विज्ञायते। योगमेव च अस्य मंत्रस्य विनियोगः कुत्र स्यात् कस्मिन् कर्मणि। यमस्य मंत्रः वर्तते परन्तु सूर्याय अर्घ्यं प्रयच्छति। विष्णोः मंत्रः वर्तते तेन मंत्रेण शिवस्य स्तुतिः क्रियते। योऽध्यापयेत् जजेद्वापि योऽध्यापयति यः पाठयति यजनं करोति याजयति पापीयान् जायते तु सः स खलु पापी भवति पापीयान्। अन्यत्रापि उक्तं ऋषिछन्दा दैवतानि ब्राह्मणार्थं स्वराद्यपि अविदित्वा प्रयुञ्जानो मंत्रकंटक उच्यते। ऋषि छंदा दैवतानि ऋषि छंद देवतानां ज्ञानं विना यो हि ब्राह्मणार्थं स्वराद्यपि मंत्रे स्वरस्य काचित् प्रक्रिया वर्तते। यथा यजुर्वेदे उदात्तः अनुदात्तः स्वरितः स्वरितस्य अष्टौ भेदाः। तो मंत्रस्य वाचने भवति हस्तप्रदर्शनं स्वराणां प्रदर्शनं स्वराणां ज्ञानम् आवश्यकं। न क्रियते चेत् तर्हि किं भवति क्लेशः दुःखं जायते। तस्मात्
मंत्र ज्ञानम अविदित्वा प्रयुञ्जानः न जानाति प्रयोगं करोति। प्रयोगे दक्षाः पटवः धुरन्धराः प्रयोगं कुर्वन्ति, परन्तु न ऋषिर्ज्ञानं न छन्दसः ज्ञानं न दैवतज्ञानं च विद्यते। तर्हि मंत्रकंटकः इति संज्ञया उपाधिकृतः। असतादृशः जनः तादृशः जनाः मंत्रकंटकाः इति संज्ञया तो ग्रंथकारेण अंगीकृताः। स्वरो वर्णोऽक्षरं मात्रा विनियोगोऽर्थ एव च मंत्रं जिज्ञासमानेन वेदितव्यं पदे पदे। किं किं वेदितव्यं वर्तते, किं ज्ञानम् आवश्यकं। एकः प्रयोगकर्ता अस्ति, तस्य कृते किम् आवश्यकम् अस्ति, किं तेन कर्तव्यं। स्वरः वर्णः अक्षरं मात्रा विनियोगः। प्रथम नियमः विनियोगः। मंत्रः सर्वे समानाः एव दृश्यन्ते। संहितायाम् एकस्वरेण पाठः पठ्यते। इखेतोर्जेत्वाखं ब्रह्म इत्यन्तं यावत्। मंत्र मध्ये क्वापि विनियोगः न प्राप्यते। प्रयोग ज्ञानम् पृथक् क्रियते। तथा च तो मंत्रस्य पाठः पृथक् भवति। वेदितव्यं पदे पदे एकैकस्य मंत्रस्य पदस्य पदच्छेदं कृत्वा ततः प्रयोगं कुर्यात्। मंत्राणां दैवतं छन्दः निरुक्तं ब्राह्मणान् ऋषीन् कृत्तद्धितादींश्च अज्ञात्वा यजन्तो यागकंटकाः। यागकंटकाः सद्गुरु शिष्यस्य कथनम् अस्ति। यत् मंत्राणां देवतं छन्दः बारंबारम् एकस्यैव क्रियाकलापस्य विषयस्य तो प्रयोगान्तरेण प्रमाणान्तरेण साधनं करोति। यत् यदि मंत्राणां दैवतं छन्दं निरुक्तमपि आवश्यकं, निर्वचनम् आवश्यकं। ब्राह्मणान् ऋषीन् कृत्तद्धितादींश्च अज्ञात्वा कृदन्तज्ञानं तद्धितज्ञानम् अज्ञात्वा जजन्तः यागकंटकाः। ये याजयन्ति ते यागकंटकपदेन भाजिताः विद्यन्ते। ऋष्यादिकं परिज्ञाय यज्ञमतन्द्रितः। अतः ऋष्यादि ज्ञानम् अवश्यमेव कर्तव्यम्। एकः मंत्रः, एकः श्लोकः महाभारतस्य सद्गुरुशिष्येन दत्तः। स च श्लोकः अस्माकं कृते विशेषेण ध्यातव्यो वर्तते। चत्वारि कर्माण्यभयप्रदानि भयं प्रयच्छत्ययथा कृतानि। चत्वारि कर्माण्यभयप्रदानि भयं प्रयच्छन्त्ययथा कृतानि। मानाग्निहोत्रम् उत्तमानमौनं मानेनाधीतम् उत्तमानयज्ञः। चत्वारि कर्माणि अभयप्रदानि। अभयप्रदानि भयरहितानि कर्माणि चत्वारि परिगणितानि विद्यन्ते। महाभारतकारस्य वचनं सद्गुरुशिष्येन उद्धृतम्। चत्वारि कर्माणि, कानिचित् चत्वारि कर्माणि विद्यन्ते। तेषां चतुर्णां कर्मणां प्रयोगे अभयप्रदानि अभयलाभो भवति। भयस्य वातावरणं न जायते। अभयप्रदानि चत्वारि कर्माणि सन्ति। तथा च भयं प्रयच्छन्ति अयथा कृतानि।
परंतु तान्येव चत्वारि कर्माणि भयं प्रयच्छन्ति कदा तो अयथाकृतानि। यथाकृतानि किं भवति? तो कृतं यथाकृतम् इत्युक्ते किं? यथा संपादितं यथा प्रोक्तं कृतं यथाकृतं। कृतम् अनतिकृत्य, कृतम् अनतिक्रम्य, कृतम् इति यथाकृतं। न कृतं तो अयथाकृतं, तानि अयथाकृतानि। अव्ययीभाव समासः। कृतम् अनतिक्रम्य यथाकृतं, न यथाकृतं अयथाकृतं, तानि अयथाकृतानि। अयथाकृतानि भयं प्रयच्छन्ति तानि चत्वारि कर्माणि। तथा च यथाकृतानि किं कुर्वन्ति? तो अभयप्रदानि चत्वारि कर्माणि विद्यन्ते यानि अभयप्रदानि भयरहितानि भवन्ति। अयथाकृतानि, अयथाकृतानि इत्युक्ते शास्त्रविरहितानि कर्माणि, अयथाकृतानि विधिरहितानि कर्माणि, ज्ञानरहितानि कर्माणि, ऋषिज्ञानरहितानि कर्माणि, छंदो विज्ञानरहितानि कर्माणि। किं तो भयं प्रयच्छन्ति तानि चत्वारि कर्माणि। तानि च विद्यन्ते मानाग्निहोत्रम्। अग्निहोत्रम्, अग्निहोत्रं कर्म वैदिकानां प्रसिद्धं प्रथमं च कर्म विद्यते। अग्निहोत्रं कः करोति? जातपुत्रः कृष्णकेशः, जातपुत्रः कृष्णकेशः, सपत्नीकः द्विजः कश्चित् अग्निहोत्रं करोति। न तु कुमारः कश्चित् अग्निहोत्रं करोति। विवाहितः भवति, जातपुत्रो भवति, दंपतिभ्यामेव इदं कर्म प्रशस्तं अग्निहोत्रम्। न तो अग्निहोत्र इत्युक्ते अग्निमध्ये द्रव्याणां घृतस्य वा चरोः पुरोडासस्य प्रक्षेपः, तथा नास्ति। यतो अयथाकृतानि भवति यदि तद् मानाग्निहोत्रं। मानाग्निहोत्रं, मान इत्युक्ते प्रमाणाग्निहोत्रं, प्रमाणेन कृतम् अग्निहोत्रं, प्रमाणेन साधितम् अग्निहोत्रं। किं तत् प्रमाणं? प्रातर्जुह्यात्, उदिते जुह्यात्, अनुदिते जुह्यात्, उदिते अनुदिते चैव समयाध्युषिते तथा सर्वथा वर्तते यज्ञ इति यं वैदिकी श्रुतिः। भगवान् मनुः प्रोवाच। अयं भावः यत् मानाग्निहोत्रं, प्रमाणाग्निहोत्रं, प्रमाणेन साधितम् अग्निहोत्रं। कः समयः, किं द्रव्यं, कः कर्ता, कः कालः, कश्च देशः इति सर्वोपि नियमः द्रष्टव्यः वर्तते। मानाग्निहोत्रम् उत अपि च मानमौनं। मौनं, मौनं किं? मानमौनं, मानेन मौनं, प्रमाणेन मौनं, प्रमाणेन धृतं मौनं, साधितं मौनं। न्यायस्य अवसरः वर्तते, अहं मौनी अस्मि, मौनेन भवति। न किंचित् भूते कक्षायां गत्वा आचार्यः मौनेन भवति, न पाठयति। अपराधं दृष्ट्वा न किंचित् वदति, मौनेन भवति। मानाग्निहोत्रम् उत मानमौनं। मानमौनं, मानेन धृतं मौनं, प्रमाणेन धृतं मौनं।
मौनं तथा च मानेन अधीतं प्रमाणेन अधीतं। यतो हि अस्माकं वैदिकानां काचित् परम्परा अध्ययनस्यापि परम्परा वर्तते। तस्यां परम्परायां वेदाध्ययनस्य कश्चित् नियमः शास्त्रकारेण अङ्गीकृतः। स च नियमः वर्तते उपनीतः शिष्यः भवति। उपनीताय एव विद्या देया। वेदारम्भः कालेन भवति। कस्मिन् काले वेदारम्भो भवति तस्य कालस्य निर्वाचनं वर्तते शास्त्रे। कस्मै विद्या देया, कस्मै न देया, कस्मै अदेया इति सर्वं प्रवञ्चितं शास्त्रे। तस्मात् मानेन अधीतं प्रमाणेन अधीतं। किं प्रमाणं? यथा हस्तहीनं तु योधीते स्वरवर्णविवर्जितं ऋग्यजुस्सामभिर्दग्धो वियोनिम् अधिगच्छति। वेदं पठति, संहितां पठति, हस्तसञ्चालनं न क्रियते। उच्चारणं पुस्तकं दृष्ट्वैव, न तु गुरुमुखात् उच्चारणं शृणोति न करोति। यथा श्रीश्च ते लक्ष्मीश्च पत्न्या, परन्तु पुस्तके तत्र प त ककारस्यापि संयोगः वर्तते। पुस्तकं दृष्ट्वा यदि पठति तर्हि पत्कन्या भवति। तत्र यमः वर्तते, यमस्य उच्चारणं भवेन्न वा भवेत् कः जानाति। सहस्रशीर्षा सहस्रशीर्षा वा किम् उच्चारणं तत्र। तस्मात् मानेन अधीतम् उत मानयज्ञः, उत अपि च मानेन यज्ञः, मानेन प्रमाणेन सम्पादितः यज्ञः। तस्मात् इमानि चत्वारि कर्माणि मानाग्निहोत्रम् उत मानमौनं मानेन अधीतम् उत मानयज्ञः। मानयज्ञः चत्वारि कर्माणि अभयप्रदानि भयं प्रयच्छन्ति अयथाकृतानि। मानाग्निहोत्रम् उत मानमौनं मानेनाधीतम् उत मानयज्ञः। तस्मात् प्रमाणेन भाव्यं। यत् शास्त्रकारस्य कियान् विचारः, कः विचारः, केन विधिना अध्ययनं, केन विधिना यागः इति सर्वं विज्ञाप्य विज्ञाय एव कार्यं कर्तव्यम्। अतः अनेन प्रकारेण तो शास्त्रस्य सर्वानुक्रमण्यः आरम्भः अद्य कृतः। प्रियतां परमेश्वरः। ओं विष्णवे नमः। ओं विष्णवे नमः। ओं विष्णवे नमः।